पुरासुरावर्षशतं रणेषु निरन्तरेषु द्वदनुग्रहेण विजित्य दैत्यान् जननीमपि त्वां विस्मृत्य दृप्ता नितराम्बभूवुः मयैव दैत्या बलवत्तरेण हता न चान्यैरिति शक्रमुख्याः देवा अभूमन्नतिदर्पवन्तस्त्वं देवि चान्तः कुरुषे स्महासं तच्छित्तदर्पासुरनाशनाय तेजोमयं यक्षवपुर्दधाना त्वं नातिदूरे स्वयमाविरासीस् त्वां वासवाद्या ददृशु सुरौघाः सद्य किला तैरिधं किं माया सुरीवेति ततो मघो न अग्निर्नियुक्तो भवतीमवाप्तः पृष्टस्त्वया कोऽसि कुतोऽसि चेति स चाह सर्वैर्विदितोऽग्निरस्मिं अय्येवतिष्ठत्यखिलं जगच्च शक्नोमि दग्धुं सकलं हविर्भुं मद्भिर्यतो दैत्यगणार्जिताश्च इति शुष्कतृणं त्वमेकं पुरो दहैतदाशूं एवं ज्वलन्नग्निहृदं च दग्धुं कुर्वन् प्रयत्नं न शशाकमत्तः स नष्टगर्वः सहसा निवृत्तस्तो वज्रभृतानि युक्तः त्वां प्राप्तवान् अग्निवदेव पृष्टोः देवी स्वमाहात्म्यवचो बभाषे मां मातरिश्वाणमवेहि सर्वे व्यापारवन्तो हि मयैव जीवाः न प्राणिनः सन्ति मया विना च गृह्णामि सर्वं चलयामि विश्वम् इत्युक्तमाकर्ण्यतृणं तृणं तदेव प्रदर्श्य चैत्तच्चलयेत्य भाणीः प्रभञ्चनस्तत् स च कर्म कर्तुम् अशक्त एवास्तमदो निवृत्तः अतातिमाणि अग्निं च वायुं च हसन्नवाप त्वां यक्षरूपां सहसा तिरोभूः सोदह्यतान्तः स्वलघूभीत्या अथ श्रुताकाशवचोऽनुसारी ह्रीङ्कारमन्त्रं सचिराय जप्त्वा पश्यन्नु मां त्वां करुणाशुनेत्रां नणामभक्त्या क्षितिलाभिमानः ज्ञानं परं त्वन्मुखतः सलब्ध्वा कृताञ्जलिर्नम्रशिरा निवृत्तः सर्वामरेभ्यः प्रददौ ततस्ते सर्वं त्वदिच्छावशगं व्यजानन् ततः भवन्तु मर्त्याश्च विनम्रशीर्षाः अन्योन्यसाहाय्यकराश्च सर्वे मायुद्धवार्ता भुवनत्रयेस्तु। त्वदिच्छया सूर्यशशाङ्कवह्नी वाय्वादयो देविसुरास्वकानि कर्माणि कुर्वन्ति न ते स्वतन्त्राः तस्यै नमस्तेस्तु महानुभवे